कविं कवीनामवस्रस्तं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोतिभिस्सेदसाधनं श्रीमन्महागणाधिपतये नमः। ॐ नमे विसृणयामदेवाः भद्रं पश्येमाक्षवृद्धजत्राः स्थिरैरङ्गैः स्पष्टवाङ्गस्तनोभिः देवदेवहितं यतायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवानुजानमवशिष्यम् अवपुरस्तात् अवदक्षिणार्तात् अवोत्तरार्तात् अवजोद्धार्तात् त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दादिदेहोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तद्योजाय सर्वं जगदिदं दयलयमेष्यते सर्वं जगदिदं दय प्रत्येते कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवत्सवरं गणादीं पूर्वमुत्सार्य वर्णादीं तदनन्तरम् अर्धेन्द्रलसितं तदा कारेण रुद्धम् एतत्त्वमनुष्यरूपं गकारपूर्वरूपम् अनुस्वारस्यान्त्यरूपं हिन्दरुद्धररूपं नादसन्तानं सगुंहितासन्तेः गणगर्जेः ऋषर्गायत्री स्कन्दः श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्ते बिभ्राणं मौलिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धानलिब्धाङ्गं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतन्तजस्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः। नमो गणपतये नमः प्रमदपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। भक्तिकर्णे विष्णुनयामदेवाः स्तुष्टवाग्स्तनोभिः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अनुष्टगायः योधावादित्यः परमपुरुषदये रुद्रो देवता अग्निरायेति बीजं शिवधरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्बराज्योत्सते सदश्रीकेतुः अग्निहोत्रात्मने अनुष्टाभ्यां नमः गरुडपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरोढपशमन्दात्मने अनामिकाभ्यां नमः रक्तात्मने करदलकरक्ताभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने दरदे स्वाहा चातुर्मास्यात्मने जिगायै वषटे निरूढपशमन्दात्मने कवचाय गुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटे
सहस्राय भटे भूर्भुवत्सुरोमिति दिग्बन्धः ध्यानम् आपादाननमस्तलान्तं भुवनब्रह्माण्डमाविस्फुरते ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दमन्तामृतैः अष्टाकाप्लगमेकमेकमणितं दृष्टाणवाकाञ्चमन्ये ध्याये दीप्तिर्जगे शुभपदं विभ्रोणञ्चेत्शिवं ब्रह्माण्डव्याप्तदेकां कण्ठे कालाकबन्धा गतिकला चण्डकोदण्डास्ताः द्रक्षा रुद्राक्षमाला प्रकटित भवताम्बवा मूर्तिभेदाः पंचमे मयच्चमे प्रियञ्चमे कामच्चमे कामच्चमे सौमनश्चमे भद्रञ्चमे श्रेयश्चमे वस्यश्चमे यशश्चमे भगश्चमे द्रविणञ्चमे ताचमे क्षेमश्चमे त्रियश्चमे विश्वञ्चमे महश्चमे संयच्चमे ज्ञात्रञ्चमे गोश्चमे भृजोश्चमे धीरञ्चमे लयश्चमृतञ्चमे मृतञ्चमे क्मञ्चमे नामयच्चमे दीर्घायत्वञ्चमे नमित्रञ्चमे भयञ्चमे सुगञ्चमे जयनञ्चमे धूढाचमे दुतिनञ्चमे ओर्चमे सोनृत ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतोदगिरवे नमः नमस्ते अस्तुरन्वने बाहुभ्यामुदते नमः या दयुषशिवतमा शिवं बभूवते तनः शिवादरव्यायातवदया रुद्रपटया या ते रुद्रशिवा तनोरघोरापापकाशिनी नस्तनवासन्तमया गिरिशन्ता विजागतीः यामिषङ्गिरिढं तास्ते बिवर्षस्तवे शिवाङ्गिरित्रदाङ्करमाहिकं जयपुरुषं जगते यथा नः सर्वमिज्जगदयक्ष्मकुङ्कुमनासते अद्य बोधति वर्ताप्रथमो दैव्यो विडके अधीकश्चर्वान् सर्वाश्च यातधान्यः अदव्यस्ताम्रो अरुणभुतभद्रस्वमङ्गलः हे जयमाकं रुद्रावितो दक्षत्रदास्तवत्रतो वैशाखं जेडरीमहे उदैनं गोपालनु सन्नतु सन्मदार्यः उदैनं विश्वाभूतादिविष्णोमटयादिनः नमोऽस्तनीलग्रीवाय सहस्राक्षाय मेढुजे ये अस्य दत्त्वानो गन्धेभ्यो करन्नमः प्रमुञ्च तन्वनत्वं पयोरार्त्नियोज्याम् अवदत्य धनस्त्वगं सहस्राक्षदते सुते निजीर्घशल्यानामुखा शिवो न सुमना भव विज्यन्दनकवर्तिनो विशल्यो बाणवागन्नुता याते एतर्मेणष्टमास्ते भूमते तनः तगास्मान् विष्णुदत्तमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नारदाय धृष्णवे परिते धन्वणो हेतिरस्मान् मृणक्क विश्वतः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय नमो हिरण्यभागवे सेनान्ये द्विजाञ्जपतये नमो नमो वृक्षेभ्यो अरिकेशेभ्यः पशूनां पतये नमो नमः षष्ठीधराय पतीनां पतये नमो नमो बब्लुदाय विव्याधिनेन्नानां पतये नमो नमो अरिकेशायोपवीतिने पुष्टानां पवस्य हेत्यै जगधां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां पतये नमो नमः शोताय हन्त्याय वनानां कण्ण கையிடுறா நீ அங்க நேரா பாரு கையிடு கையிடு அப்பா கையிடு नाम पतये नमो नमो भुवन्तगे वारिवस्कृताय उडतीनां पतये नमो नमः उच्चैर्घोषाय पतये नमो नमः कृष्णवेदाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुवाय निशङ्किने वञ्चते परिवञ्चते निशैरवे परिचरायारण्यानां पतये नमो नमः श्रीकाविभ्यो पतये नमो नमः सिमभ्यो नक्तञ्जरभ्यः प्रगर्तानां पतये नमो नमः उष्णेशिने गिरिजराय कुलञ्जानां पतये नमो नमः इषुमभ्यो आदन्वाणे
आयत्सभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयत्सभ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः भ्यश्च वो नमो नमः तिष्ठद्भ्यो दामद्भ्यश्च वो नमो नमः समाभ्यः सभापतिभ्यश्च वो नमो नमः सेभ्यः नमः आभ्यादिनेभ्यो विविध्यस्तेभ्यश्च वो नमो नमो गणाभ्यश्च कुम्मतेभ्यश्च वो नमो नमः सेभ्यः प्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महभ्यः वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः तक्षभ्यो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादे शैलभ्यः शनिभ्यश्च वो नमो नमः सोभ्यः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीगन्धाय च नमः कवर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च तन्मने च नमो गिरिजाय च विविष्टाय च नमो वीडष्टमाय जेठमदे च नमो रस्वाय च वामनाय च नमो बृहदे च परिणीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च शीघ्रियाय च देभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो कन्याय च पुत्र्याय च नमः सौभ्याय च वृद्धिधर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुजेनाय च सुरदाय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च सुतसेनाय च नमो दृष्टवे च प्रवृताय च नमो दूताय च प्रहिताय च नमो निलङ्घिने च कृतिमते च नमस्तीर्णे च वेदायुधिने च नमः स्वायुधाय च सुतङ्गणे च नमः श्रुत्याय च पत्याय च नमः काट्याय च देव्याय च नमः सूर्याय च रथस्याय च नमो नान्याय च वैसन्ताय च नमः कूप्याय च भट्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वात्याय च वास्तव्याय च वास्तुवाय च नमः सोमाय च